स्वाहा वासो अग्ने विश्वरूपगुं संवयसविभावसो समर्पयामि वस्त्रान्ते आत्मनीयं जलं समर्पयामि। यज्ञोपवीतं परमं भवेतं प्रजापतिर्यत् सहजं पुरस्तादायुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु ते। यज्ञोपवीतं समर्पयामि आत्मनीयं जलं आत्मनीयं जलं समर्पयामि। त्वाङ्गलिकायता नरः पवमानायेन्दवे अभिदेवा ईयक्षते। लोकलज्जानिवारार्थे उत्तरी वस्त्रं समर्पयामि। उत्तरी वस्त्रान्ते आत्मनीयं जलं समर्पयामि। त्वाङ्गन्धर्वाय कण त्वामिन्द्र त्वां बृहस्पतिः त्वामोघदेशो वो राजा विद्वान् मुच्यत अक्षन्नमीमदन्तजवप्रिय अधूखत अस्तोखत स्वभानवो बिभ्राणविष्टयामति जोजामिन्द्रते ओखधीः प्रतिमो तद्वां पुष्पवतीः प्रसूवरीः अस्वा इव सजित्वरीर्भिरुधः पारैः माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। काण्डात् काण्डात् प्ररोहन्ति परुखः परुखपरि एवानो दुर्भे प्रतनु सहस्रेण सतेन च इदं विष्णुविचक्रमे त्रेधानि तदे पदं मा समूढमस्य पाकुसुरे स्वाहा। बभूवैः पर्येति वायुञ्जायेतिं परिबाधमानः विश्वावरुणाः निर्वान् पुमा पुमा गुंसं परिपातु विश्वतः सिन्धोरिव प्राध्वने सुघनासो वातभ्रमयः पतयन्ति जवाः घृतस्य धारा अनुघो न वाजी काष्ठाभिन्दन्नुर्मिलिः पिन्वमानः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुखीयमामृता तौ ब्राह्मणः समुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य वैश्यः पद्याकुशौद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रावायुः प्राणश्च मुखादग्निरजायत। इमौ धूपदीपौ प्रदर्शयामि हस्तौ प्रक्षालय। नाभ्यासीदन्तरिक्षको श्रेष्ठौर्द्योः समवर्ततां पद्भ्यां भूमिर्दिशः श्रोत्रार्थधा लोकान् नैवेद्यं निवेदयामि नैवेद्यान्ते ध्यानं ध्यानार्थे आत्मनीयं जलं समर्पयामि। प्राणा स्वापानाय स्वाव्यानाय स्वावन्दे पाने मुद्रा पोषं जलं समर्पयामि। हंसः प्रजतां वरुगा गन्धते सोममवतु मदाय रसो अच्युतः। सर्वर्णाते गन्धाञ्जलिं समर्पयामि। इदं फलं मया देव स्थापितं पुरुषस्तव तेन मे तव भवेत् जन्मनि। ऋतुफलानि समर्पयामि। कृताया पूजाया साधुर्या कृतमदक्षिणां समर्पयामि। भूतस्य जातः पतिरेकः आसीत् सदा धारविद्यामुदे मां तस्मै देवाय हविषा विधेम। कृताया पूजाया साधुर्या कृतमदक्षिणां समर्पयामि। दक्षिणां सुराप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय सुधियाग्रविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं स्वकृतिना भवनेश्वरलक्ष्मी पापाध्वनां कृतधियां हृदयेषु बुद्धे श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देव विश्वं। नमो नमस्ते स्फटिका प्रभाय सुश्वेतहाराय सुमङ्गलाय सपासहस्ताय जदासनाय जलाधिनादाय नमो नमः। दासपाणि नमस्तुभ्यं पत्नी जीवनाय यावत् कर्म समाप्ते तावन्तं स्वस्ति नो भव। प्रार्थना पूर्वक। अष्टौ रक्तपिसङ्गनेत्रनीलां भ्रुवङ्गमङ्गसुरा रोचचण्डमयोखमण्डलमुखं दुःखापाहं दुःखिनां कौपीनां कटिसूत्रभौञ्जिर्युगात्मना प्राणादीशपदारविन्दनेत्रं स्वातन्त्र्यतां वन्दिशां ध्यायैवं सम्प्रार्थये प्रार्थितां रुद्रावतार संसार दुःखभार भारक लोललांगुलपाते नाराते निपात श्रीरामचन्द्र मधुपाय मानस लोललांगुलपाते नाराते निपात बाली गोद्रकांत सुग्रीव लोचन प्रभो लोललांगुलपाते नाराते निपात सीताविरामादि सावंग सीते स्तारक लोललांगुलपाते नाराते निपात रक्षो राज प्रतापाग्नि देवाना जगन्ना लोललांगुलपाते नाराते निपात रस्ता स्वास्थ राक्षसा मोदिमंत्र लोललांगुलपाते नाराते निपात उच्च उच्च भूमि जगन्नाथ निमंत्र लोललांगुलपाते नाराते निपात जगन्मोरुलंग पारावार विलग्राजे सतरेक विगतना लोललांगुलपाते नाराते निपात जानकी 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 देवा रत्न लोललांगुलपाते नाराते निपात महावीर दिवेश अवतार लोललांगुलपाते नाराते निपात वैदेवी रामकांत राम लोललांगुलपाते नाराते प्रमोदते मारुतप्रसादात्। वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वाताध्वजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। सह सर्वबरोधमासदस्वः वासोऽग्ने विश्वरूपगुं संव्यय सविभावसो हनुमद्देवताभ्यो नमः। जलं समर्पयामि। ज्योतिका सह सर्वबरोधमासदस्वः वासो अग्ने विश्वरूपगुं संव्यय सविभावसो सुगन्धीनि मालत्यादीनि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। पुष्पहारं पुष्पमालां समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जायाहेतिं परिबाधमानः हस्तनो विश्वायुनानि विद्वान् भूमान् भूमाकुशां परिपातु विश्वतः सिन्धोरिव प्राध्वने सुघनासो वातप्रमियः पतयन्ति जवाः घृतस्य धारा अर्घो न वाजे काष्ठाभिन्दनुर्मिभिः पिन्वमानः त्र्यम्बकं जयामहे सुगन्धिं पुटिवदनं वा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् धूरसि धूर्वधूर्वन्तान् धूर्वतन् ज्योत्स्नान् धूर्वतितान् धूर्वजं वयं धूर्वा महादेवानामसि वणितमगोचरितमं पवितमं दुष्टतमं देवहूतमं चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखाद् निरजायत। धूपं दीपं दर्शयामि। हस्तौ प्रक्षालनं नैवेद्यं नाभ्या आसीदन्तरिक्षको श्रेष्ठोर्द्यौः समवर्तता पृथिव्यां भूमृतिशः श्रोत्रा तथा लोकान् अकल्पयन्। जलं समर्पयामि। समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां तस्मै देवाय हविषा विधेम। समर्पयामि। नमस्करोमि। मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये। प्राणाञ्जलि समर्पयामि। अनेन द्रव्यकृतादनेन। इदं नमः। ॐ इन्द्राय स्वाहा। इदम् इन्द्राय नमः। ॐ अग्नये स्वाहा। इदम् अग्नये नमः। ॐ सोमाय स्वाहा। इदं सोमाय नमः। प्रियवधूं भवामहे निधीनां तानि गणपते स्वाहा। अम्बे अम्बे कम्बालिके नमानेतिकशनासत्सुगां स्वाहा। राजा सोमस्माकं ब्राह्मणानां सोमाय स्वाहा। ॐ भौमाय स्वाहा। ॐ भूतस्वाग्ने प्रतिदाग्ने तमेता पूर्ते स्वगोष्ठिलेतापयनिषा अस्मिन् सदस्ते अधितसुनि विश्वे देवा यजमानससीदः बुधाय स्वाहा। ॐ बृहस्पते अधियगर्यो अरेहादिमधुवादिगतिभजनेतो जगीतयक्षवसर्गप्रजातसमानदेहि स्वाहा। ॐ अन्नात्मनिदिशो रसं प्रमादितं पयः सोमं प्रजापति हरितेन सुतमिन्द्रियं विमानगो सुतमन्दस इन्द्रसेन्द्रियमिदं पयोमिदं मधुसुताय स्वाहा। ॐ सन्नो देवी रविजय आपो भवन्तमेतै सन्नो रविश्रवन्तु। ॐ शनिश्चराय स्वाहा। ॐ कया नसुरा आभुवतो ते सदा पिता सखा कया प्रतिष्ठया कृतामि स्वाहा। ॐ केतं कणवण्डकेतवे पेहो प्रजापे सत्य केतवे स्वाहा। ॐ अधिदेवताभ्यः स्वाहा। ॐ प्रत्यधिदेवताभ्यः स्वाहा। ॐ गणपत्यादि पञ्चलोकपालेभ्यः स्वाहा। ॐ वास्तुस्पतये स्वाहा। ॐ क्षेत्राधिपतये स्वाहा। ॐ इन्द्रादिदशदिक्पालेभ्यः स्वाहा। ॐ अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः तरेभ्यः तव सर्वेभ्यो नमस्तुभ्यः स्वाहा। अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः तरेभ्यः स्वाहा। हनुमत शत्रुंजय स्तोत्रमाला मंत्रस्य श्रीरामचंद्रसि नाना छंदांसि श्री महावीर हनुमान देवता मारुतात्मा इति असौ बीजम् अंजनी सुधृति हम्पे शक्ति ओम हा हा इति कीलकं श्रीराम भक्त इति ह्रां प्राण श्रीराम रक्षानंदकर इति ह्रां ह्रीं ह्रीं जीवः कुमाराधिपराधिपत्य शत्रुंजय स्तोत्रमाला मंत्र भूमि विनियोगः। श्रीशे स्वाहा। शिखाई बखड़ त्वचाय हुम दत्राय बहुषल पाठ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वाताजवं वानरयूथं श्रीरामदूतं शरणं प्रपद्ये। हनुमते नमः। श्रीमन्तं हनुमन्तमातर्भोभित्तरूभाजितं चालपदबालद्वैरिवैन्द्रियं चामीकरादिप्रभम् अष्टौरं रक्तपिसङ्गनेत्रनलितं भूभङ्गमङ्गस्फुरा क्रोधच्छन्नमयूखमङ्गलमुखं दुःखापहं दुःखिनां कौपीनं कटसूत्रमोञ्जनुगं देहं विदेहात्मदा प्राणाधिपदारविन्दनिर्दं स्वान्तं कृतान्तं दिशा ध्यात्वैवं समराङ्गैषीस्तपदानि स्वहितपङ्कजे सम्पूज्या किल भोजनकृतिना सम्प्रार्थयेत प्रार्थिता। लोललाङ्गुलपातेनारादिनिपातय स्वाहा। मर्कटादिपमार्कण्डामण्डासकारकालोललाङ्गुलपातेनारादिनिपातय स्वाहा। अक्षयन्नपविनिदाचातिथिगोपचयङ्करालोललाङ्गुलपातेनारादिनिपातय स्वाहा। रुद्रावतार संसार दुःखभारकारकालोललाङ्गुलपातेनारादिनिपातय स्वाहा। श्रीरामचरणाम्भोजवधूवाय मानसालोललाङ्गुलपातेनारादिनिपातय स्वाहा। बालिकेतरतकसुग्रीवमोचनप्रभलोललाङ्गुलपातेनारादिनिपातय स्वाहा। सीता विरहमारी सभंगसीते सदारकालोललाङ्गुलपातेनारादिनिपातय स्वाहा। रक्षो राजप्रभावज्ञातयमान जगद्रालोललाङ्गुलपातेनारादिनिपातय स्वाहा। ग्रस्ते स जगत्स्वस्तस्य राक्षसं भोजनद्रालोललाङ्गुलपातेनारादिनिपातय स्वाहा। उच्च गुच्छ भूमि जगत्पालपन्तनालोललाङ्गुलपातेनारादिनिपातय स्वाहा। जगन्मनोरङ्गपारमारविलङ्कनालोललाङ्गुलपातेनारादिनिपातय स्वाहा। स्वाहा ग्रस्ते स जगत्स्वस्तस्य राक्षसं भोजनद्रा लोलालाङ्गूलपातेन स्वाहा उच्च गुच्छ भूमि जगत्पातना लोलालाङ्गूलपातेन स्वाहा जगन्मनोजगन्नङ्गपारमारविलङ्कना लोलालाङ्गूलपातेन स्वाहा स्मृतमात्र संसीत पूर्वाक्रिया लोलालाङ्गूलपातेन स्वाहा रात्रिश्च चमुराशि जानकी जानकी जानी प्रेम पात्र भरत लोलालाङ्गूलपातेन स्वाहा हेमादिग्महावीरा वीरेशावतारका लोलालाङ्गूलपातेन स्वाहा वैदेही विग्रह लोलालङ्गूलपातेन स्वाहा वज्राङ्गनखत्रेष्टं स्वाहा अखर्व गर्व गन्धर्व पर्वतेन स्वाहा लोलालङ्गूलपातेन स्वाहा लक्ष्मण प्राण संस्कार लोलालाङ्गूलपातेन स्वाहा रामादिव्य स्वाहा द्रोणाचल समुखेक्षा समुतिवक्षा भैरवा लोलालाङ्गूलपातेन स्वाहा सीताशीर्वाद संपन्न समस्त लोलालङ्गूलपातेन स्वाहा स्वाहा इदमग्ने श्रीशक्ति नमः ॐ भू स्वाहा इदमग्ने नमः ॐ भूः स्वाहा इदमवावे नमः ॐ पूर्णा दर्वे परा पाता सुपूर्णा पुनरा पाता भसनेव विकरीणा वाहा इखमूर्जग्गो सातकरातो ॐ पुनस्तवा द्वितीया रुदरा बसवः समेन्धाता पुनर्ब्रह्माणो वसुनेतजनैः घृतेन तवान्तां वा वर्धय सरस्वत्याः सन्तु जजमानस्य कामाः पूर्णा दर्वे परा पूर्णा पुनरापता भवनेव विकरीणावाह एकमूर्जगो सतकरतो स्वाहा इदं पूर्णाहुत्यै नमः ॐ वसोः पवित्रमसि शतधार वसोः पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनातु वसोः पवित्रेण शतधारेण सुतवा कामधुक्षः स्वाहा इदं वसुभ्यो नमः यजमानस्य आशीर्वादः ॐ दीर्घ गायुस्तवोखधे घनिता यस्मै च तवा खनाम्यहम् अतो त्वां दीर्घायुर्भूत्वा शतबले साविरोहता बाधा प्रशमनं त्रैलोकस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्भैर्विनाश यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतं प्राप्स्यसे भूतले चिन्तार्था सफला सन्तु पूर्णा सन्तु मनोरथा शत्रूणां बुद्धिनाशोऽस्तु मित्राणां बुधयस्तव चिन्तित मनोरथ परिपूर्णोऽस्तु नमः पार्वती पतये हर हर महादेव।